श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 51 सर्गः। इत्युक्त्वा हनुमांस्तत्र चीरकृष्णाजिनाम्बराम् अब्रवीत्तां महाभागां तापसीं धर्मचारिणीम्। इदं प्रविष्टाः सहसा बिलं तिमिरसंवृतं क्षुत्पिपासा परिश्रान्ताः परिखिन्नाश्च सर्वशः। महद्धरण्या विवरं प्रविष्टास्म पिपासिताः इमां स्त्वेवं विधान् भावान् विविधान् अद्भुतोपमान् दृष्ट्वा वयं प्रव्यथिताः सम्भ्रान्ता नष्टचेतसः। कस्यैते काञ्चना वृक्षाः तरुणादित्यसन्निभाः शुचीन्यभ्यवहार्याणि मूलानि च फलानि च। काञ्चनानि विमानानि राजतानि गृहाणि च तपनीयगवाक्षाणि मणिजालावृतानि च। पुष्पिताः फलवन्तश्च पुण्याः सुरभिगन्धयः एते जाम्बूनदमयाः पादपाः कस्य तेजसा। काञ्चनानि च पद्मानि जातानि विमले जले कथं मत्स्याश्च सौवर्णाः दृश्यन्ते सह कच्छपैः। आत्मनस्त्वनुभावाद्वा कस्य वै तत्तपोबलम् अजानतां नः सर्वेषां सर्वमाख्यातुमर्हसि। एवमुक्ता हनुमता तापसी धर्मचारिणी प्रत्युवाच हनुमन्तं सर्वभूतहिते रता। मयो नाम महातेजाः मायावी वानरर्षभा तेनेदं निर्मितं सर्वं मायया काञ्चनं वनम्। पुरा दानवमुख्यानां विश्वकर्मा बभूवः येनेदं काञ्चनं दिव्यं निर्मितं भवनोत्तमम्। स तु वर्षसहस्राणि तपस्तप्त्वा महद्वने पितामहाद्वरं लेभे सर्वमौशनसं धनम्। विधाय सर्वं बलवान् सर्वकामेश्वरस्तदा उवास सुखितः कालं कञ्चिदस्मिन् महावने। तमप्सरसि हेमायां सक्तं दानवपुङ्गवं विक्रम्यैवाशनिं गृह्य जघानैष पुरन्दरः। इदं च ब्रह्मणा दत्तं हेमायै वनमुत्तमं शाश्वतः कामभोगश्च गृहं चेदं हिरण्मयम्। दुहिता मेरुसावर्णेः अहं तस्याः स्वयं प्रभा इदं रक्षामि भवनं हेमाया वानरोत्तमा। मम प्रियसखी हेमा नृतगीतविशारदा तया दत्तवरा चास्मि रक्षामि भवनं महत्। किं कार्यं कस्य वा हेतोः
कान्ताराणि प्रपद्यथ कथं चेदं वनं दुर्गं युष्माभिरुपलक्षितम् शुचीन्यभ्यवहार्याणि मूलानि च फलानि च भुक्त्वा पीत्वा च पानीयं सर्वं मे वक्तुमर्हसि इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 51 सर्गः।